आचार्यवर्य वार्तावली कार्यक्रमे भवतां हार्दं स्वागतमस्तु। नमो नमः। नमस्कारः। भवद्भिः वार्तावली कार्यक्रमे अहम् आहूतः अस्मि, तस्मात् अहं बहून् धन्यवादान् प्रकटयामि। आचार्यवर्य सर्वादौ अहं प्रष्टुमिच्छामि यत् पाली प्राकृत भाषायोः शास्त्रीयभाषात्वेन प्रतिष्ठापना जाता। कथम् अनुभूयते भवता? प्रशासनेन कृतस्य एतस्य कार्यस्थ पाली विद्वत् समाजे का नाम प्रतिक्रिया वर्तते? सर्वेपि पाली भाषा अध्येतारः पुनः प्राकृतभाषा अध्येतारः भारतसर्वकारस्य विशेषतः प्रधानमन्त्रिणः श्री नरेन्द्र मोदी महोदयस्य अ, बहु एतस्य कार्यं प्रति बहु उत्साहिनः सन्ति, धन्यवादान् च प्रकटयन्तः सन्ति, कृतज्ञतां च ज्ञापयन्तः सन्ति सर्वेपि। एतत् सर्वं ज्ञात्वा अहं तु व्यक्तिगतरूपेण अत्यन्तं प्रसन्नतां प्रकटयामि, बहु प्रसन्नः अस्मि। विद्वत्समाजः प्रसन्नः अस्ति अद्य एतत् सर्वं दृष्ट्वा ज्ञात्वा च। आचार्यवर्य पाली प्राकृतयोः शास्त्रीयभाषात्वेन प्रतिष्ठापनस्य इतिहासः कीदृशः आसीत्? अथ च कथं वा इदं सिद्धम्? वस्तुतः पाली प्राकृत उभयपि भाषे शास्त्रीभाषे वर्तेते। सर्वकारः अपि एते भाषे शास्त्रीभाषे स्तः इति स्वीकरोति, किन्तु एतयोः भाषयोः इदानीं यावत् शास्त्रीभाषात्वेन तत्र प्रकाशनं स्वीकरणं न जातमासीत्। इदानीं सर्वकारेण एतत् सर्वं स्वीकृतमस्ति यत् ये उभयपि भाषे शास्त्रीयभाषे वर्तेते इति। अधुना भारते एतस्मिन् काले बहवः प्रयासाः जाताः सन्ति। सामाजिकाः अपि इदानीं पालिं पठितुं वाञ्छन्ति, यतोहि इदानीं विपස්සना साधनायाः प्रसारः जायमानः अस्ति सम्पूर्णेऽपि विश्वे। तेन ये जना विपස්සनां साधनां कुर्वन्ति ते इच्छन्ति यत् भगवतो बुद्धस्य शिक्षा अपि ते पठन्तु इति। तस्मात् पाली भाषायाः बहु जिज्ञासा, पाली भाषां प्रति तेषां जिज्ञासा वर्धिता वर्तते। आचार्यवर्य मम अग्रिमः प्रश्नः अस्ति यत् इयं भाषा तु संस्कृतेन अत्यधिकं साम्यं भजते। कः अत्र हेतुः? पाली शिक्षणे अस्य कः लाभः अस्ति? वस्तुतः संस्कृतेन सह पाली भाषायाः साम्यम् अत्यन्तं वर्तते। भवन्तः यदि पाली त्रिपिटकस्य अध्ययनं कुर्वन्ति चेत् स्पष्टरूपेण ज्ञास्यन्ति यत् अस्माकं या वैदिकी संस्कृतभाषा अस्ति, वैदिकसंस्कृतम् अस्ति, तेन सह अस्माकं त्रिपिटकस्य ग्रन्थानां बहु साम्यं वर्तते, बहुत्र साम्यं वर्तते। भवन्तः यदि सुत्तनिपात नामकस्य ग्रन्थस्य अध्ययनं कुर्वन्ति, तत्र बहवः वैदिकसंस्कृतस्य छान्दस् भाषायाः प्रयोगाः यथा तथं दृश्यन्ते। वस्तुतः किं जातं, यदा संस्कृते परिष्कारः जातः अथवा आचार्येण महर्षिणा पाणिनिना यदा संस्कृतं कृतं, तदानीं बहवः वैदिकाः प्रयोगाः ततः निस्सारिताः, किन्तु ते सर्वेपि प्रयोगाः अद्यापि पाली भाषायां दृश्यन्ते। पुनश्च पाली संस्कृतयोः अत्यधिकं साम्यम् अस्ति। अहम् एकम् उदाहरणं वदामि। यथा बुद्धो विहरति इति यदि वयं पाली भाषायां वदामः, बुद्धो विहरति, संस्कृते यदि एतस्य एव वाक्यस्य यदि संस्कृतं कुर्मः, संस्कृतछायां कुर्मः चेत् बुद्धः विहरति अथवा संधिसहितं बुद्धो विहरति एवं भवति। तर्हि पाली भाषायामपि बुद्धो विहरति, संस्कृते अपि बुद्धो विहरति। संस्कृतज्ञ अस्ति, सः बहु सारल्येन पाली भाषां ज्ञातुं शक्नोति। बहवः ये पूर्वतनाः आचार्याः आसन्, यथा डी कोसाम्बी, भिक्षु जगदीश काश्यप, महापंडित राहुल सांकृत्यायन,
एते सर्वेपि आचार्याः संस्कृतज्ञाः मूलतः, किन्तु संस्कृतं पठित्वा एते बहु सारल्येन पालीभाषामपि ज्ञातवन्तः। एवं प्रकारेण उभयोः भाषयोः बहु साम्यमस्ति। पुनः संस्कृतज्ञाः पालिं ज्ञात्वा सम्यक् अभ्यस्य पालीभाषां पठितुं, ज्ञातुं, अनुसन्धानं कर्तुं शक्नुवन्ति। महोदय, भारतीयज्ञानपरम्परायां संस्कृतपालीप्राकृतानां स्रोतभाषात्वेन अङ्गीकारो भवति। पालीभाषायां कीदृशी भारतीयज्ञानपरम्परा व्यवस्था विद्यते? सत्यमस्ति इदं। प्राच्यभाषासु संस्कृतं, पाली, प्राकृत इति भाषात्रयं विद्यते। यत्र भारतीयज्ञानपरम्परा विद्यते तत्र च पालीभाषायां बहवः तादृशाः विषयाः सन्ति। त्रिपिटकस्तु तत्र वर्तते एव, किन्तु अत्र व्याकरणशास्त्रे बहवः ग्रन्थाः सन्ति। तत्र प्रस्थानत्रयं वर्तते। कच्यान व्याकरणसम्प्रदायः, मोग्गलान् व्याकरणसम्प्रदायः, पुनश्च सद्दन् इति व्याकरणसम्प्रदायः इति सम्प्रदायत्रयमस्ति। एतेषु त्रिषु अपि सम्प्रदायेषु प्रायः 150 ग्रन्थाः व्याकरणशास्त्रे एव रचिताः सन्ति। अत्र अलङ्कारशास्त्रीयग्रन्थाः सन्ति, छन्दशास्त्रीयग्रन्थाः सन्ति, उत्तोदय इत्यादयः। पुनश्च आयुर्विज्ञानसम्बद्धाः ग्रन्थाः लभ्यन्ते, यथा भेषजमञ्जूषा इत्यादयः। अतः अहं चिन्तयामि अत्र भारतीयज्ञानपरम्परायाम् अस्याः भाषायाः अत्यधिकं महत्त्वम् अस्ति। अत्र च महान् ज्ञानराशिः लभ्यते इति। महोदय, पालीभाषायाः प्रसारः दक्षिण एशिया देशेषु वर्तते। तत्र पाली पाठ्यक्रमेषु, बुद्धविहारेषु च पाठ्यते। भारतीयानां वैदेशिकानां च संस्थानाम् अनेन पाली विषयको कीदृशी शैक्षणिकी, सांस्कृतिकी च सम्बद्धता भवितुमर्हति? इदं सत्यमस्ति। इदानीं संस्कृतेपि वयं वदामः वसुधैव कुटुम्बकम् इति। पाली माध्यमेन इदं कुटुम्बकं नूनमेव वयं फलीभूतं कर्तुं शक्नुमः। यतोहि दक्षिण एशिया देशेषु पालीभाषायाः प्रसारः जातः अस्ति। तत्र तु सातत्यं वर्तते। यथा किञ्चित् पूर्वं मया उक्तं, दक्षिण एशिया देशेषु पालीभाषायां बहवः ग्रन्थाः रचिताः सन्ति। तत्र पाली पाठ्यते अपि। अस्माकं देशे अपि शनैः पालीभाषायाः प्रसारः जायमानः अस्ति। यदि वयं परस्परं प्रयत्नेन पाण्डुलिपीनां प्रकाशनं कुर्मः, मिलित्वा शब्दकोशान् निर्मास्यामः, विविधान् च तादृशान् कार्यक्रमान् आयोजिष्यामः चेत् बहु नैकट्यम् आगमिष्यति एतेषु देशेषु। आचार्यवर्य, पाली भगवतो बुद्धस्य उपदेशस्य भाषा अस्ति, तस्मात् सर्वत्र समाद्रियते। किं भविष्यति काले पाली संवर्धनेन बुद्धशिक्षाः प्रचारिताः भविष्यन्ति वा? इदं सत्यमस्ति। भगवतो बुद्धस्य शिक्षाः मूलतः पालीभाषायां विद्यन्ते। यतोहि भगवता अस्यामेव भाषायाम् उपदेशः प्रदत्तः आसीत्। इयं च भाषा पूर्वं मागधी इति उच्यते स्म। सा एव कालान्तरेण पाली इति जाता अस्ति। अधुना किम् अस्ति, तत्र विपश्यना विद्यायाः प्रचारः जायमानः अस्ति। अतः ये विपश्यना साधकाः सन्ति ते पाली भाषां पठितुम् इच्छन्ति। परस्परम् एवं भाषायाः प्रचारेण शिक्षाणां प्रसारेण भाषायाः प्रसारः भविष्यति। आचार्यवर्य, भविष्यकाले अनेन शास्त्रीयभाषात्वप्रदानेन काः सम्भावनाः समुदिताः भवितुमर्हन्ति? भवद्भिः उत्तमः प्रश्नः पृष्टः। यत् एषा भाषा इदानीं पालीभाषा शास्त्रीयभाषा जाता अस्ति। अनेन भविष्यति काले केन्द्रीयपाली संस्थानम् उद्घाटितं भवेत्। अथ च मम मनसि सर्वदा भवति यत्
भारते सर्वेषुपि विश्वविद्यालयेषु यथा संस्कृतविभागाः सन्ति तद्वदेव पालीविभागाः अपि उद्घाटिताः भविष्यन्ति। एवमेव विद्यालयेषु अपि तत्र यदि केन्द्रीयविद्यालयेषु पालीविषयः कक्षा षष्ठतः आरम्भः भवति तर्हि देशे वृत्तीनां वर्धनं भविष्यति। बहवः शिक्षकाः भविष्यन्ति, प्राध्यापकाः भविष्यन्ति। अनेन अस्य विषयस्य संवर्धनं भविष्यति, प्रचारः भविष्यति, प्रसारः भविष्यति। एवं पालीवर्धनेन राष्ट्रस्य अपि वर्धनं भविष्यति इति। आचार्यवर्य भवता अस्मत् कार्यक्रमाय समयः कल्पितः तदर्थं वार्तावलीपक्षतः दूरदर्शनपरिवारपक्षतः भवते भूयो भूयो धन्यवादः। नमो नमः। धन्यवादाः भवद्भिः एवं समयः दत्तः, अवसरः प्रकल्पितः, तस्मात् अहं भवतां प्रति अपि बहून् धन्यवादान् कृतज्ञतां च प्रकटयामि। धन्यवादाः। नमो नमः। अहो स्पष्टं हि अवगतं यत् पालीभाषायां रचितं गतं विशालसाहित्यं